मुनित्रयं नमस्कृत्य तदुक्तेः प्रभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अव्ययं विभक्ति समीप समृद्धि रुद्रता भावात्या संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्य योगपद्य सादृश संप्रति साकल्यांत वचनेषु इति सूत्रस्य उदाहरणं वयं पश्यन्तः स्मः। संप्रति तत्र बहूनि उदाहरणानि अस्माभिः दृष्टानि। यथार्थस्य उदाहरणम् अस्माभिः द्रष्टव्यम्। यथार्थाः के भवन्ति इति चेत् गतकक्षायाम् अस्माभिः किञ्चित् अधीतं। योग्यता वीप्सा पदार्थानतिवृत्ति सादृश्यानि यथार्थाः इति। तत्र योग्यतायाः उदाहरणं दृष्टं रूपस्य योग्यम् अनुरूपम् इति। अद्य प्रभृति वयम् अग्रे किञ्चित् अवलोकयामः। वीप्सायाः उदाहरणं द्रष्टव्यमस्ति। वीप्सायाः उदाहरणं तावत् प्रत्यर्थम् इति। अर्थम् अर्थं प्रति इति लौकिकविग्रहवाक्यम्। अर्थ ङस् प्रति सु इति अलौकिकविग्रहवाक्यम्। अर्थम् अर्थं प्रति प्रत्यर्थं दिनं दिनं प्रति प्रतिदिनं वारं वारं प्रति प्रतिवारं वर्षं वर्षं प्रति प्रतिवर्षं दिनं दिनं प्रति प्रतिदिनम् इति एतानि सर्वाण्यपि उदाहरणानि वीप्सायाः भवन्ति। अर्थ ङस् प्रति सु इति स्थिते अव्ययं विभक्तिसमीप इत्यादिसूत्रेण यथार्थे वीप्सायाम् अव्ययीभावसमासः अत्र अर्थ ङस् प्रति सु इति स्थिते समासानन्तरं सुपो धातुप्रातिपदिकयोः इत्यनेन प्रातिपदिकावयवयोः सुपोः लुग् भवति। लुकि इदानीम् अव्ययं विभक्ति इति सूत्रेण समासः। तत्र पदद्वयमस्ति, अव्ययमिति एकं पदं, विभक्तिसमीप इत्यादि वचनेषु इति पर्यन्तं पदान्तरम्। एतयोः द्वयोः पदयोः अव्ययम् इति प्रथमा विभक्त्यन्तेन निर्दिष्टम्। तत् प्रकृते अव्ययं प्रति इति, अतः अस्य उपसर्जनसंज्ञा भवति प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण। उपसर्जनसंज्ञायाम् उपसर्जनं पूर्वम् इत्यनेन प्रतिशब्दस्य पूर्वनिपातः एवञ्च प्रति अर्था प्रति अर्था इति जातम्। प्रति अर्था इत्यवस्थायाम् इकोयणचि इति सूत्रेण प्रति इति इकारस्य यकारः आदेशः भवति एवञ्च प्रतुयु अर्थ इति जातं। प्रमेलने प्रत्यर्थ इति जातं। प्रत्यर्थ इति इदानीं समासः। अस्मात् समासात् विशिष्टात् कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञायां प्रथमा विभक्ते एकवचनविवक्षायां सोऽजस् अमौट् शस् टाभ्यां भ्यस् ङेभ्यां भ्यस् ङसिभ्यां भ्यस् ङसोऽसां ङि ओस् सुप् इति सूत्रेण सुप्रत्यये प्रत्यर्थ सु इति जाते। अव्ययीभावश्च इत्यनेन नपुंसकलिङ्गत्वं, ह्रस्वनपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः, पुनः अव्ययीभावश्च इत्यनेन अव्ययत्वम्, अव्ययादाप्सुपः इत्यनेन सुपः लुकि प्राप्ते, नाव्ययीभावादतोऽन्तपञ्चम्याः इति अम्भावः अत्र भवति। अम्भावे प्रत्यर्थ अम् इति जातम्। अमिपूर्वः इत्यनेन पूर्वरूपसन्धौ प्रत्यर्थम् प्रत्यर्थं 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 प्रत्यर्थेन प्रत्यर्थं प्रत्यर्थाभ्यां प्रत्यर्थं प्रत्यर्थैः प्रत्यर्थं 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 प्रत्यर्थात् प्रत्यर्थाभ्यां प्रत्यर्थेभ्यः प्रत्यर्थं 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 प्रत्यर्थे प्रत्यर्थं प्रत्यर्थयोः प्रत्यर्थं प्रत्यर्थेषु इति। अत्र तृतीया सप्तम्योर्बहुलम् इत्यनेन तृतीयायां सप्तम्यां च बहुलम् अम्भावः, पञ्चम्यां सुपः लुक्कपि नास्ति, अम्भावोऽपि नास्ति, रामात् रामाभ्यां रामेभ्यः इति यथा तथा भवति। अदन्तविषये एव एवं, हलन्तविषये वा अथवा इकारान्त उकारान्तादिरूपविषये अधिहरि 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 इति यथा पूर्वं दृष्टम् एकविंशति प्रत्ययेषु अपि एकमेव रूपं भवति। तृतीयं यथार्थस्य तृतीयम् उदाहरणं पदार्थानतिवृत्तिः, पदार्थानतिवृत्तेः उदाहरणं यथाशक्ति इति। अत्र शक्तिम् अनतिक्रम्य इति लौकिकविग्रहवाक्यं। शक्ति ङस् यथा सु इति अलौकिकविग्रहवाक्यं।
शक्तिंगस यथासु इति स्थिते अव्ययं विभक्ति इत्यादि सूत्रेण यतार्थे पदार्थानतिक्रमे अव्यय भाव समासः। शक्ति ngas यथासु इति स्थिते सुपो धातु प्रातिपदिकयोः इति सूत्रेण ngas इत्यस्य सु इत्यस्य लुक् भवति शक्ति यथा इति जातम्। इदानीं प्रथमा निर्दिष्टं समास उपसर्जनम् इत्यनेन यथा इति अव्ययस्य उपसर्जन संज्ञाया उपसर्जनं पूर्वम् इत्यनेन पूर्वनिपातः यथा शक्ति इति जातम्। इदानीं यथा शक्ति इति विशिष्टात् कृत्तद्धित समासाश्च इत्यनेन प्रातिपदिक संज्ञायां सुओजस् इत्यादि सूत्रेण प्रथमा विभक्ते एकवचन विवक्षायां सुप्रत्यये यथाशक्ति सु इति जाते। अव्यय भावश्च इति नपुंसकत्वं ह्रस्वनपुंसके इति ह्रस्वः अव्यय भावश्च इत्यनेन अव्ययत्वम् अव्ययादाप्सुपः इति सुपः लुके यथाशक्ति इति रूपं यथाशक्ति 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 एवं भवति। अग्रे सादृश्यस्य उदाहरणं यथार्थे सादृश्यं सादृश्यस्य उदाहरणं सहरि इति हरेः सादृश्यम् इति लौकिकविग्रहवाक्यं हरि ngas सह सु इति अलौकिकविग्रहवाक्यं हरि ngas सह सु इति स्थिते अव्ययं विभक्ति इति सूत्रेण यथार्थे सादृश्ये अर्थे अव्ययी भावसमासः। तदनन्तरं हरि ngas सह सु इति स्थिते सुपो धातु प्रातिपदिकयोः इत्यनेन सुब्लुके हरि सह इति जातम्। सह इति अव्ययम् अव्ययं विभक्ति इति सूत्रेण समासः तत्र प्रथमा विभक्त्यन्ते निर्दिष्टम् अव्ययमिति तत्प्रकृते सह इति अतः तस्य उपसर्जनसंज्ञा प्रथमा निर्दिष्टं समास उपसर्जनम् इत्यनेन उपसर्जनं पूर्वम् इत्यनेन तस्य पूर्वनिपातः एवञ्च सः हरि इति जातम्। अत्र सः शब्दस्य स इति आदेशः अत्र सः सः इति वर्तते अत्र तु स इत्येव वर्तते। कथं हकारः क्व गतः इति चेत् सः इति शब्दस्य स इति आदेशः विधीयते तत्सूत्रम् अव्ययीभावे चाकाले इति अचिरात् वयं तत्र पश्यामः अग्रिम उदाहरणे तत्सूत्रम् अस्ति स आदेशे स हरि इति जातम्। इदानीं विशिष्टात् समासात् कृत्तद्धितसमासाश्च इत्यनेन सहरि इत्यस्य प्रातिपदिकसंज्ञायां प्रथमाविभक्ते एकवचनविवक्षायां सुप्रत्यये सहरि सु इति जाते। अव्ययीभावश्च इति नपुंसकत्वं ह्रस्वनपुंसके प्रातिपदिकस्य इति ह्रस्वः अव्ययीभावश्च इति अव्ययत्वम् अव्ययादाप्सुपः इत्यनेन सुपः लुकि सहरि इति रूपं सहरि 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 एवमेव भवति। अग्रे यथार्थाः यथार्थानां चत्वारि उदाहरणानि समाप्तानि। अग्रे आनुपूर्व्यम् इति वर्तते यथार्थानुपूर्व्या इति आनुपूर्व्यस्य उदाहरणं यथा अनुज्येष्ठम् इति अनुज्येष्ठं ज्येष्ठस्य आनुपूर्व्येण इति लौकिकविग्रहवाक्यं ज्येष्ठ ngas अनुसु इति अलौकिकविग्रहवाक्यम् अव्ययं विभक्ति इति सूत्रेण आनुपूर्व्यार्थे आनुपूर्व्यर्थे अव्ययीभावसमासः। ज्येष्ठ ngas अनुसु इति अस्ति सुपो धातु प्रातिपदिकयोः इत्यनेन सुपः लुके अनुज्येष्ठ इति जातम्। इदानीम् अनु इत्यस्य उपसर्जनसंज्ञा अनु इति अव्ययम् अव्ययं विभक्ति इत्यत्र अव्ययमिति प्रथमा विभक्त्यन्ते निर्दिष्टं तत्प्रकृते अनु इति अतः अनेन सूत्रेण अस्य उपसर्जनसंज्ञायाम् उपसर्जनं पूर्वम् इत्यनेन पूर्वनिपातः अनुज्येष्ठ इति जातम्। इदानीम् अयं समासः विशिष्टात् कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा प्रथमा विभक्ति एकवचनविवक्षायां सुप्रत्ययः सुओजस् इत्यादि सूत्रेण अनुज्येष्ठ सु इति जातम्। इदानीम् अव्ययीभावश्च इत्यनेन नपुंसकत्वं ह्रस्वनपुंसके प्रातिपदिकस्य इति ह्रस्वः अव्ययीभावश्च इति अपरेण सूत्रेण अव्ययत्वम् अव्ययादाप्सुपः इति सुपः लुकि प्राप्ते अत्र नाव्ययीभावात् अतोऽन्तपञ्चम्याः अदन्तमस्ति अत्र अनुज्येष्ठ इति अदन्तमस्ति अतः नाव्ययीभावात् अतोऽन्तपञ्चम्याः इति अम् भावः अनुज्येष्ठ अम् अमि पूर्वः इत्यनेन पूर्वरूपे अनुज्येष्ठम् इति रूपं सिद्ध्यति। अग्रे यथानुपूर्व्य सादृश्य यथानुपूर्व योगपद्य योगपद्यस्य उदाहरणं सचक्रम् इति चक्रेण युगपत् इति लौकिकविग्रहवाक्यं चक्रेण युगपत् इति लौकिकविग्रहवाक्यं चक्र अनुज्येष्ठं ज्येष्ठस्य अनन्तरम्
इत्यर्थः। ज्येष्ठः पञ्चपाण्डवेषु ज्येष्ठः युधिष्ठिरः वर्तते। अनुज्येष्ठम् इत्युक्ते ज्येष्ठ क्रमशः आदौ युधिष्ठिरः, द्वितीयः भीमः, तृतीयः अर्जुनः, चतुर्थः नकुलः, तदनन्तरं सहदेवः। अनुज्येष्ठम् एते फलं खादितवन्तः। ज्येष्ठस्य आनुपूर्व्येण एते फलं खादितवन्तः इत्यर्थः। चक्रेण युगपत् इति लौकिकविग्रहवाक्यं, चक्राटा सहसु इति अलौकिकविग्रहवाक्यम्। अव्ययं विभक्ति इति सूत्रेण योगपद्यार्थे अव्ययीभावसमासः। चक्र ङस् सहसु इति स्थिते सुपोधातुप्रातिपदिकयोः इत्यनेन ङस् इत्यस्य सु इत्यस्य सुपोधातुप्रातिपदिकयोः इत्यनेन सुलोपः। स चक्र ङस् सहसु सुप्लुकि, चक्र सः इति अस्ति। चक्र सः इति स्थिते इदानीं प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यनेन सः इत्यस्य पूर्वनिपातः। सः चक्र इत्यवस्थायाम् इदं सूत्रमस्ति। सहस्य स आदेशविधायकम् अव्ययीभावे चाकाले इति पदच्छेदः, अव्ययीभावे च अकाले इति पदच्छेदः, त्रिपदं सूत्रम्। अव्ययीभावे इति अव्ययीभाव इति शब्दस्य सप्तमीविभक्ते एकवचनं, च इति अव्ययं, काले इति काल इति शब्दस्य अकारान्तपुल्लिङ्गस्य सप्तमीविभक्ते एकवचनं, न कालः इति अकालः, तस्मिन् इति अकाले। अत्र नञ् इति सूत्रेण नञ् तत्पुरुषसमासः। सहस्य सस्संज्ञायाम् इति पूर्वसूत्रात् सहस्य इति एवं सः इति च पदम् अनुवर्तते। एवञ्च अव्ययीभावे चाकाले इति सूत्रस्य अर्थः इत्थं फलति, सहस्य सः स्यात् अव्ययीभावे न तु काले इति। सः शब्दस्य स इति आदेशः भवति अव्ययीभावसमासे। यदि तत्र समासघटकीभूतवाक्ये कालवाचकः शब्दः अस्ति तदानीम् अत्र सः शब्दस्य स आदेशः न भवति। एवञ्च सः इत्यस्य स इति आदेशे स चक्र इति जातम्। प्रथमानिर्दिष्टं समासोपसर्जनं पूर्वनिपातादिकं कृतम्, अनेन स आदेशश्च कृतः। कृत्तद्धितसमासाश्च इत्यनेन विशिष्टात् प्रातिपदिकसंज्ञायां प्रथमा विभक्ते एकवचनविवक्षायां सोजस् इत्यादिसूत्रेण सुप्रत्यये स चक्र सु इति स्थिते। अव्ययीभावश्च इति नपुंसकत्वं, ह्रस्वनपुंसके प्रातिपदिकस्य इति ह्रस्वः, अव्ययीभावश्च इति अव्ययत्वम् अपरेण सूत्रेण अव्ययादाप्सुपः इत्यनेन सुपः लुकि प्राप्ते। नाव्ययीभावाद् तोम्त्वपञ्चम्याः इति अत्र सु इत्यस्य स्थाने अम् भावः, अम् इति आदेशः विधीयते। स चक्र अम् इति जातम्। इदानीम् अमिपूर्वः इत्यनेन अकार अकारयोः स्थाने अ इति आदेशे स चक्रम् इति रूपं सिध्यति। अग्रे वयं अग्रिमकक्षायां पठामः। मुनित्रयं नमस्कृत्या तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।